भगवते वासुदेवाय। नारद उवाच देवदेव नमस्तेऽस्तु भूतभावनपूर्वज। तद्विजानीहि यज्ञानमात्मतत्त्वनिदर्शनं यद्रूपं यदधिष्ठानं यतः सृष्टमिदं प्रभो। यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः। सर्वं ह्येतद्भवान् वेदभूतभव्यभवत्प्रभुः। करामलकवद्विश्वं विज्ञानावसितं तव। यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः। एकसृजसि भूतानि भूतैरेवात्ममायया। आत्मन् भावयसेतानि न पराभावयन् स्वयम्। आत्मशक्तिमवष्टभ्यवूर्णनाभिरिवाक्लमः। नाहं वेद परं ह्यस्मिन्नापरं न समं विभो। नामरूपगुणैर्भाव्यं सदसत्किञ्चिदन्यतः। स भवानचरद्घोरं यत्तपःसु समाहितः। तेन खेदयसे नस्त्वं पराशङ्कां प्रयच्छसि। एतन्मे पृच्छतः सर्वं सर्वज्ञसकलेश्वर। विजानीहि यथैवेदमहं बुद्धेऽनुशासितः। ब्रह्मोवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितं। यदहं चोदितः सौम्य भगवद्वीर्यदर्शने। नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः। अविज्ञाय परं मत्तयेतावत्त्वं यतो हि मे। येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहम्। यथार्कोऽग्निर्यथा सोमो यथर्क्षग्रहतारकाः। तस्मै नमो भगवते वासुदेवाय धीमहि। यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुम्। विलज्जमानया यस्य स्थातुमीक्षापथे मुया। विमोहिता विकथन्ते ममाहमिति दुर्धियः। द्रव्यं कर्म च कालश्च स्वभावो जीव एव च। वासुदेवात् परो ब्रह्मन्न चान्योऽर्थोऽस्ति तत्त्वतः। नारायणपरा वेदा देवा नारायणाङ्गजाः। नारायणपरा लोका नारायणपरामखाः। नारायणपरो योगो नारायणपरं तपः। नारायणपरं ज्ञानं नारायणपरा गतिः। तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः। सृज्यं सृजामि सृष्टोऽहमीक्षयैवाभिचोदितः। सत्त्वं रजस्तमयिति निर्गुणस्य गुणास्त्रयः। स्थितिसर्गनिरोधेषु गृहीता मायया विभोः। कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः। बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः। स एष भगवाल्लिङ्गैस्त्रिभिरेभिरधोक्षजः। स्वलक्षितगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः। कालं कर्म स्वभावं च मायेशो मायया स्वया। आत्मन्यदृच्छया प्राप्तं विबुभूषुरुपाददे। कालाद्गुणव्यतिकरः परिणामस्वभावतः। कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत्। महतस्तु विकुर्वाणाद्रजः सत्त्वोपबृंहितात्। तमः प्रधानस्त्वभवद्द्रव्यज्ञानक्रियात्मकः। सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा। वैकारिकस्तैजसश्च तामसश्चेति यद्भिदा। द्रव्यशक्तिक्रियाशक्तिर्ज्ञानशक्तिरिति प्रभो। तामसादपि भूतादेर्विकुर्वाणादभून्नभः। तस्य मात्रा गुणशब्दो लिङ्गं यद्द्रष्टृदृश्ययोः। नभसोऽथ विकुर्वाणादभूत्स्पर्शगुणोऽनिलः। परान्वयाच्छब्दवांश्च प्राण ओजःसहो बलम्। वायोरपि विकुर्वाणात् कालकर्मस्वभावतः। उदपद्यत तेजो वैरूपवत्स्पर्शशब्दवत्। तेजसस्तु विकुर्वाणादासीदम्भोरसात्मकम्। रूपवत्स्पर्शवच्चाम्भोघोषवच्च परान्वयात्।
विशेषस्तु विकुर्वाणादम्भसो गन्धवानभूत् परान्वयाद्रसस्पर्शशब्दरूपगुणान्वितः वैकारिकान्मनोजज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतोऽश्विवह्नीन्द्रोपेन्द्रमित्रकाः तैजसात्तु विकुर्वाणादिन्द्रियाणि दशाभवन् ज्ञानशक्तिक्रियाशक्तिर्बुद्धिप्राणश्च तैजसौ श्रोत्रं त्वघ्राणदृग्जिह्वाग्दोर्मेढ्राङ्घ्रिपायवः यदैते सङ्गता भावा भूतेन्द्रियमनोगुणाः यदायतननिर्माणेन शेकुर्ब्रह्मवित्तमम् तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयं ससृजर्ह्यदः वर्षपूगसहस्रान्ते तदण्डमुदकेशयम् कालकर्मस्वभावस्थो जीवो जीवमजीवयत् स एव पुरुषस्तस्मादण्डं निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिबाह्वक्षः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरधः सप्त सप्तोर्ध्वं जघनादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः हृदा स्वर्लोकपुरसा महर्लोको महात्मनः ग्रीवायाञ्जनलोकश्च तपोलोकस्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्याञ्चातलं क्लिप्तमूरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलम् पातालं पादतलत इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्ना इति वा लोककल्पना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पञ्चमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।